శ్రీ గురుచరణం శ్రీమన్నారాయణీయం దశక 24 ప్రహ్లాద చరితం వృత్తం శిఖరిణి హిరణ్యాక్షే పౌత్రి ప్రవరవపుషా దేవభవతా హతే శోకక్రోధగ్లపితధృతిరే తస్య సహజః హిరణ్యప్రారంభః కశిపురమరారాతి సదసి प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो विदातारं घोरं स खलु तपसि त्वानचिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन् इन्द्रात् अहरत दिवं त्वामगणयन् निहन्तुं त्वां भूयः तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तः ददितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् भियायातं मत्वा सकलु जितकाशी निववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणे अधिगतभवत् भक्तिमहिमा स वै जात्या दैत्य शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणतां सुरारीणां हास्यं तव चरणदास्यं निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिषे क्षच्चिरममुं गुरुप्रोक्तं चासौ इदमिदमभद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृदे अधीतेषु श्रेष्ठं किमिति परिपृष्टेऽथ तनये भवद्भक्तिं वर्या अभिगदति पर्या कुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वदोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैदष्टोऽप्यनशनगराहारविदुतः गिरीन्द्रावक्षिप्तोऽपि अहह परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडाम् अभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनको गुरोक्त्या तद्गेहे किल वरुणपाशैस्तममृणत् गुरो चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं रुषान्दः प्राहैनं कुलहतककस्ते बलमिति बलं मे वैकुण्ठः तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरो यमगदीत् अरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भं चलितकरवाळोदिति सुतः अतः पश्चात् विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् दशक 25 नरसिंह अवतारः वृत्तं शार्दूलविक्रीडिता
तम्बे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आगूर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्पः कश्चन सम्पपात चलितोऽप्यबोजभूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषि महासम्भ्रम्भिणी स्तम्भतः सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो किं भीषणमेतदद्भुतमिति व्युत्भ्रान्तचित्ते सुरे विस्फूर्जद्धवलोग्ररोमविकसत् वर्ष्मा समाजृम्भताः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। तप्तस्वर्णसवर्णगूर्णदतिरूक्षाक्षं सटाकेसर प्रोत्कम्पप्रणिकुम्भिताम्बरमहो जीयातवेदं वपुः व्यातव्याप्तमहादरी सकमुखं खड्गोग्रवल्गन्महा जिह्वा निर्गमदृश्यमानसमुहादंष्ट्रायुगोड्डामरम् उत्सर्पद्वलिभङ्गभीषणहनुं हृस्वस्तवीयस्तरग्रीवं पीवरदोषतोद्गतनक क्रूरां सुधूरोल्बणं व्योमोल्लङ्घि घनाघनोपमग्न प्रध्वाननिर्धावित स्पर्धालुप्रकरं नमामि भवतः तं नारसिंहं वपुः नूनं विष्णुरयं निहन्म्यमुमिति भ्राम्यद्गदाभीषणं दैत्येन्द्रं समुपाद्रवन्तमधृताः दोर्भ्यां पृथग्भ्याममुं वीरो निर्गलितोदगड्गपलगौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवन ग्रासोद्यं त्वामहो भ्राम्यन्तं दिदिचाधमं पुनरपि प्रोद्गृह्य दोर्भ्यां जवात् द्वारे तोरुयुगे निपात्य नखरान् व्युत्काय वक्षो भुवि निर्बिन्दन्निधगर्भनिर्भरगलत् रक्ताम्बुभक्तोत्सवं पायं पायमुदैरयो बहुजगत् संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तोन्नमद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं चाखाद्यमाने त्वयि भ्राम्यद्भूमिविकम्पितां बुधिकुलं व्यालोलशैलोत्करं प्रोत्सर्पत्कचरं चराचरमहो दुस्तामवस्थां दधौ तावन्मांसवपाकराळवपुषं घोरान्त्रमालाधरं त्वां मध्ये सभम् इद्धरोषमुषितं दुर्वारगुर्वारवम् अभ्येतुं न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखाः प्रत्येकमस्तोषत भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यमपये कारुण्यभाराकुलः शान्तस्त्वं करमस्य मूर्ध्नि समदाः स्तोत्रैरतोद्गायतः तस्या कामधियोऽपि ते नितवरं लोकाय चानुग्रहम् एवं नाटितरौद्रचेष्टितविभो श्रीतापनीयाभिध श्रुत्यन्तस्फुटगीतसर्वमहिम अत्यन्तशुद्धाकृते तद्दादृङ्निखिलोत्तरं पुनरहो कस्त्वां परोल्लङ्घयेत् प्रह्लादप्रिये हे मरुत्पुरपते
सर्वामयात् पाहि मां प्रह्लादप्रिये हे मरुत्पुरपते सर्वामयात् पाहि मां प्रह्लादप्रिये हे मरुत्पुरपते सर्वामयात् पाहि मां सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द नारायणाखिल गुरो भगवन्नमस्ते।